हरि ओम। काव्यार्थापत्य अलंकारः समाप्तः। काव्यलिंगालंकारः जितोऽसि मंदकंदर्प मच्चित्ते त्रिलोचनः त्रिलोचनः। ओके समी अभूत् एतदभूत् अर्थान्तरन्यासालंकारः। अर्थान्तरन्यासालंकारो नाम उक्तिरर्थान्तरन्यासः स्यात् सामान्य विशेषयोः इति। सामान्य विशेषयोः उक्तिः अर्थान्तरन्यासः। सामान्य वाक्यार्थः कश्चित् भवति, विशेष वाक्यार्थः कश्चित् भवति। यत्र सामान्य वाक्यार्थेन विशेष वाक्यार्थः समर्थ्यते अथवा यत्र विशेष वाक्यार्थेन सामान्य वाक्यार्थः यदि समर्थ्यते तर्हि तत्र अर्थान्तरन्यासालंकारः भवति। एवं अत्र सामान्य विशेषयोः उक्तिः अर्थान्तरन्यासः। तत्रापि सामान्यं विशेषः इति भवति। तत्र कदाचित् सामान्यं प्रस्तुतं भवति, विशेषः अप्रस्तुतं भवति, अथवा विशेषः प्रस्तुतं भवति, सामान्यं पुनः अप्रस्तुतं भवति। किं सामान्यं नाम किं, विशेषः नाम किम् इति भवत्याः मनसि चिन्ता वर्तते। ज्ञातं तस्य अर्थात् अत्र उदाहरणं पश्यतु। हनुमान् अब्धिमतरत् दुष्करं किं महात्मनाम्। ज्ञातं वा? अत्र हनुमान् अब्धिम् अतरत् इति वर्तते। अयं वाक्यार्थः विशेषवाक्यार्थः। हनुमान् इति कश्चन पुरुषः समुद्रस्य उल्लङ्घनं कृतवान् इति वर्तते। अयं विशेषवाक्यार्थः। अनन्तरं सामान्यवाक्यार्थः किं वदति? महात्मनां दुष्करं किम्, महात्मनां सर्वं सुलभं भवति। अयमपि हनुमान् महात्मा वर्तते, अतः समुद्रस्य तरणं तस्य दुश्शकं न इति। यत् विशेषवाक्यार्थः वर्तते, हनुमान् अब्धिमतरत् इति, तादृशप्रस्तुतं विशेषं सामान्येन वाक्येन समर्थ्यते। सामान्येन अर्थेन, अर्थात् अप्रस्तुतेन अर्थेन समर्थ्यते। अप्रस्तुतार्थः कः? दुष्करं किं महात्मनाम्। महात्मनां लोके किं दुष्करम्? अतः हनुमान् अब्धिम् अतरत्। यदि हनुमान् समुद्रस्य तरणं कृतवान् तर्हि भवत्येव महात्मनां सर्वं सुलभं वर्तते लोके इति। सामान्यवाक्यार्थेन विशेषवाक्यार्थः अत्र समर्थितो वर्तते। तदेव उच्यते। एवञ्च विशेषे प्रस्तुते सति तेन सह अप्रस्तुतसामान्यस्य न्यासः एकः अर्थान्तरन्यासः। अर्थान्तरन्यासः, न्यासः नाम निक्षेपणं, स्थापनं, कथनम् इत्यर्थः। एवञ्च प्रस्तुते विशेषे तेन सह अप्रस्तुतस्य सामान्यस्य न्यासः यदि क्रियते तर्हि अर्थान्तरन्यासः। अथवा सामान्ये प्रस्तुते तेन सह विशेषस्य अप्रस्तुतस्य न्यासः यदि क्रियते तर्हि द्वितीयः अर्थान्तरन्यासः भवति। Where a general and a particular, that means special statement or expression. One is general statement, then another one is the particular or special statement. So the both statements are expressed here, where Hanuman Abdimatarat Dushkaram Kim Mahatmanam. Here the two types of
general statement and a special statement is both are expressed here. So the figure of speech is called Arthantaranyasa. When a particular idea is relevant, that means prastutam. When a particular idea is relevant, it is substantiated by a general statement, and when a general idea is relevant, it is substantiated by a particular statement. Thus, there are two kinds of Arthantaranyasa Alankara. So here, Hanuman Abdimatarate, this is a particular, it is not a general statement, it is a particular idea. So it is relevant one, it is Prastuta Vakyartaha. So Hanuman Abdimataratu, Hanuman Samudrasya Uttaranam Kritavan. Iti Uktam. Hey, how can it possible? If somebody asks like that, so it is substantiated by a general statement. The general statement is Dushkaram Kim Mahatmanam. What is impossible for the Mahatmas? Everything is possible for Mahatmas. Okay? That Hanuman here, the particular idea that Hanuman crossed the ocean. So it is substantiated by a general idea. What is impossible for great men? Everything is possible for great men. So here the one type of Arthantaranyasa Alankara is here. Okay? Atra idam avadeyam samanya visheshayoho nyase samarthya samarthaka bhavaha avashyam bhavati. Arthantaranyasa Alankare एकः वाक्यार्थः सामान्यो भवति, अपरश्च विशेषः भवति. परन्तु काव्यलिङ्गालङ्कारे समर्थ्यसमर्थकभावः तत्रापि वर्तते, परन्तु सामान्यविशेषभावः तत्र न उपलभ्यते. एवञ्च काव्यलिङ्गे केवलं समर्थ्यसमर्थकभावः प्रदत्तः. अत्र पुनः अर्थान्तरन्यासा अलङ्कारे सामान्यविशेषभावोऽपि वर्तते, समर्थ्यसमर्थकभावोऽपि वर्तते. एवञ्च अनयोः अलङ्कारयोः मध्ये अयमेव भेदः. समर्थ्यसमर्थकयोः सामान्यविशेषसम्बन्धे सति अर्थान्तरन्यासः अलङ्कारः, तदन्यनिष्पाद्यनिष्पादकभावादिसम्बन्धे काव्यलिङ्गालङ्कारः इति उभयोः भेदः सिद्धः. The difference between the Kavilinga and as well as Arthantaranyasa Alankara, it must be noted, where the relation between the two ideas is Samarthya Samarthaka Bhava, it is Arthantaranyasa Alankara. Where the relation between the two ideas, and in that idea also one is relevant and another one is irrelevant. If it is any other shape such as Nishpadya Nishpadaka Bhava, etc., it is Kavilinga Alankara. So, the difference between the two Alankaras are, it is stated like this. सामान्येन विशेष समर्थन रूपस्य अर्थान्तरन्यासस्य इदम् उदाहरणम्. किम् इदम् उदाहरणं वर्तते? हनुमान् अब्धिमतरत् दुष्करं किं महात्मनाम्. अत्र हनुमान् अब्धिम् अर्थात् समुद्रम् अतरत्. अतरतु नाम तीर्णवान् इत्यर्थः, लङ्घितवान् इति अयं विशेषः अर्थः. दुष्करं किं महात्मनाम् इति सामान्यः अर्थः. एवञ्च अत्र सामान्येन विशेषः अत्र समर्थितो वर्तते. हनुमान् crossed the ocean.
What is impossible for great men? Here, the particular idea that Hanuman crossed the ocean is substantiated by the general idea what is impossible for great men. So, hence, the figure of speech is called Arthantaranyasa Alankara. Okay? अस्यैव अपरम् उदाहरणम् एवं वर्तते. दिवाकराद्रक्षतियो गुहासु लीनं दिवाभीतमिबन्धकारं क्षुद्रेऽपि नूनं शरणं प्रपन्ने मम त्वमुच्चैः शिरसां तथैव. कुमारसम्भवे वर्तते अयं श्लोकः. कालिदासस्य कुमारसम्भव महाकाव्ये अयं श्लोकः दृश्यते. तत्र दिवाकरात् रक्षति यो गुहासु लीनं दिवाभीतम् अंधकारं रक्षति इव. तत्र हिमालय मध्ये गुहाः आसन्. तत्र caves, there are so many caves. In that caves, a thick andhakara, a tamassu, the darkness is situated there. So this Kavi Kalidasa is telling like that. Divakarat rakshati yo guhasu leenam divabhitam ivandakaram. Divabhitam andakaram. Diva अर्थात उदयकाल सूर्योदयकालः दिवसकालः. दिवसकालेन दिवा भीतं दिवसकालेन भयग्रस्तं किम् अंधकारम्. यतः यत्र कुत्रापि प्रकाशः भवति तत्र अंधकारस्य नाशः भवति. अतः दिवाभीतमिव वर्तते अंधकारम्. अतः अंधकारं किं कृतम् अंधकारं साक्षात् गुहां प्रविष्टं सत् वर्तते अंधकारम्. दिवाकरात् रक्षति यो गुहासु लीनं दिवाभीतम् इवान्धकारम्. कः एवं करोति? हिमालयः इति उच्यते. हिमालय पर्वतस्य अभिमानी वर्तते हिमालयः. सः किं कृतवान्? दिवाभीतम् अंधकारं दृष्ट्वा दिवाकरात् सूर्यात् त्वाम् अहं रक्षणं करोमि इत्युक्त्वा गुहासु अंधकारं निक्षिप्य रक्षितवान्. ज्ञातं वा? हरि ओम्. किञ्चित् ज्ञातं. किञ्चित् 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 ज्ञायते सर्वदा. इदानीं ज्ञातं किल? कदाचित् अहं पूर्णतया दिवाभीतम् अंधकारम्. अंधकारः वर्तते किल? अंधकारः नाम तमः. तमः दिवसेन भीतः अयम् अंधकारः भीतः इव प्रतिभाति इति उत्प्रेक्षा क्रियते. अत्र यद्यपि किं भवति, हिमालयस्य गुहासु गाढान्धकारः भवत्येव, सहजतया भवति. परन्तु कविः किं करोति इदानीं? नैव अयं हिमालयः प्रपन्नानां शरणागतानां पुरुषाणां कृते सर्वदा रक्षणं करोति इति वक्तुम् एवम् उत्प्रेक्षां करोति. अंधकारः हिमालयं प्रति गत्वा अहं दिवसात् अहं भीतः, अतः मम रक्षणं करोतु इति अयम् अंधकारः हिमालयस्य समीपे प्रार्थितवान्. तदानीं किं कृतवान् अयं हिमालयः? दिवाकरात् सूर्यात् रक्षणं कर्तुम् अंधकारं गृहीत्वा
स्वकीय गुहासु सम्यक् निक्षिप्तवान्। तेन किम् अभूत्? गुहासु सूर्यस्य रश्मयः न प्रविशन्ति, अतः तत्र अन्धकारं तथैव भवति। Mhm. एवञ्च हिमालयः अन्धकारं रक्षितवान् इति कविः उत्प्रेक्षां करोति। ततः परं ज्ञातम्? सः किं वदति? क्षुद्रामपि क्षु हम्म? अ, वदतु। हम्म। द्वितीयपदे सः किं वदति एतत् न ज्ञातं मया। द्वितीयपदे नाम क्षुद्रेऽपि नूनं। क्षुद्रे तद् न उक्तं मया इदानीं। अस्तु अस्तु। तद् न उक्तं। हा? एतद् Mhm. ज्ञातं किल? हा, ए ए एवम् पूर्वं उत्प्रेक्षां कृतं। ज्ञातम् आम्। हा, ये अयम् अयं पुनः विशेषार्थः, अयं पुनः प्रस्तुतः विशेषार्थः। Mhm. यतः हिमालयस्य वर्णनं क्रियते कालिदासेन, अतः अयं विषयः, अयं वाक्यार्थः प्रस्तुतो वर्तते। Mhm. प्रस्तुतस्य अस्य विशेषवाक्यार्थस्य समर्थनं करोति कालिदासः। क्षुद्रेऽपि नूनं शरणं प्रपन्ने मम त्वमुच्चैः शिरसां सतीव इति। सः किं वदति? उच्चैः शिरसाम्, उच्चैः शिरसां न इत्यस्य अर्थः कः? महात्मनाम्। उच्चैः शिरसां नाम महात्मनां, महात्मनां अ, ममत्वम् अतीव, ममत्वं पुनः, ममत्वं नाम प्रेमातिशयः, ममत्वं नाम अयं मदीयः इति भावना, तदेव ममत्वम्, अर्थात् प्रीतिविशेषः। केषु प्रीतिविशेषः भवति महात्मनाम् इति चेत्, यः पुरुषः, यः कोऽपि पुरुषः महात्मानं प्रति गत्वा मम रक्षणं करोतु इति इति शरणं गच्छति, तर्हि महात्मानः किं कुर्वन्ति? शरणागतं तं पुरुषं कथमपि रक्षणं कुर्वन्ति। ओके? हा, अयं पुनः जनरल स्टेटमेंट। हा, हा, जनरल स्टेटमेंट किं? सर्वदा महात्मानः, महात्मनः शरणं हा, हा, ददति। महात्मानः शरणङ्गतानां पुरुषाणां रक्षणं कुर्वन्ति इति Mhm. जनरल स्टेटमेंट, Mhm. सामान्यवाक्यार्थ। Mhm. अनेन सामान्यवाक्यार्थेन अत्र किं, कस्य समर्थनं क्रियते? तद् अस्मात् अन्धकारस्य हिमालयोऽपि महात्मा वर्तते, सः तत्समीपम् आगतस्य अन्धकारस्य, सूर्यात् भीतस्य अन्धकारस्य गुहायां निक्षिप्य रक्षणं कृतवान् Mhm. इति तस्य समर्थनम् अत्र कृतम्। अतः सुन्दरम्। अतः विशेषवाक्यार्थः वर्तते, तस्य समर्थनं पुनः सामान्यवाक्यार्थेन अत्र कृतम्। अतः अत्र विशेषेण सामान्यसमर्थनरूपस्य अर्थान्तरन्यासस्य, अल सामान्येन विशेषसमर्थनस्य रूपस्य अर्थान्तरन्यास अलङ्कारस्य इदमुदाहरणं भवति। अत्र अर्थः न लिखितः, परन्तु अस्य अर्थः कः इति ज्ञातं किल? उच्चैः शिरसां क्षुद्रे, प्रपन्ने क्षुद्रेऽपि यः शरणागतो भवति, क्षुद्रः अल्पोऽपि जनः यदि महात्मनां समीपं गत्वा अहम् अनाथः, अहं शरणागतोऽस्मि इति यदि नमस्कारं करोति, प्रपन्ने क्षुद्रेऽपि उच्चैः शिरसां ममत्वं अ, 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 नूनं ममत्वम् अतीव ममत्वं वर्तते इति। ज्ञातं वा? ज्ञातम्।
ज्ञातं इति नैव ज्ञातमाचार्य नैव नैव मया प्रश्नः क्रियते वक्तव्यं तत्र हा अस्तु। सतीव इत्यस्य अर्थः कः तत्र सती इव हा सती हा समीचीनं किं हम्म। कथं कुत्र अन्वयः हम्म। सतीव हा प्रपन्ने सति वेरि गुड् समीचीनं तदेव सती सप्तमी इति उच्यते किल तदेव क्षुद्रेऽपि उच्चैः शिरसां क्षुद्रेऽपि शरणं प्रपन्ने सति उच्चैः शिरसां नूनं ममत्वम् इव नूनं ममत्वम् इव इति समीचीनम् अनन्तरम् इदानीं विशेषेण सामान्यसमर्थनस्य उदाहरणं दीयते उदाहरणं गुणवद्वस्तु संसर्गात् याति स्वल्पोऽपि गौरवं पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते समीचीनं वर्तते गुणवद्वस्तु संसर्गात् यः कोऽपि पुरुषः गुणवान् भवति विद्वान् भवति तस्य संपर्कं यः करोति तस्यापि पुनः लोके गौरवं मान्यता उपलभ्यते ज्ञातं वा यः गुणवान् वर्तते विद्यावान् वर्तते तस्य संपर्कं यः करोति तत्समीपे यः गौरवं तस्यापि पुनः कदाचित् गौरवं सम्माननं कदाचित् भवति इति दिस् इस् द जनरल स्टेटमेंट अयं तु सामान्य वाक्यार्थः गुणवद्वस्तु संपर्कात् याति स्वल्पोऽपि गौरवम् गुणवद्वस्तु यद्वर्तते तस्य वस्तुनः संसर्गात् संपर्कात् स्वल्पोऽपि अल्पोऽपि जनः गौरवं याति महत्त्वम् अथवा सम्मानतां गच्छति इति अर्थः अयं जनरल स्टेटमेंट अस्य समर्थनं कथं भवति पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते अयं विशेषवाक्यार्थः पुष्पमाला वर्तते ज्ञातं वा स्त्रियः किं कुर्वन्ति पुष्पमालां शिरसि धारयन्ति पुष्पमालां कुत्र निक्षिपन्ति शिरसि पुष्पमालां निक्षिपन्ति स्त्रीणां कृते तत्र स्त्रीणां मनसि किं वर्तते पुष्पाणां पुनः शिरसः उपरि यदि अलङ्क्रियते तर्हि तर्हि सौन्दर्यम् अधिकं भवति अतः किं कुर्वन्ति पुष्पमालां शिरसि धारयन्ति शिरसि गृह्णन्ति स्थापयन्ति परन्तु पुष्पेण साकं तत्र किञ्चित् सूत्रं वर्तते किल सूत्रं मीन्स थ्रेड या कापि स्त्री केवलं सूत्रं स्वीकृत्य शिरसः उपरि निक्षिप्यते वा शिरसः उपरि निक्षिपति वा या कापि स्त्री नैव निक्षिपति यदि पुष्पाणां बन्धनार्थं यत् सूत्रम् उपयुक्तं वर्तते यत् सूत्रं तत्र संयोजितं वर्तते किल अतः पुष्पमालामेव स्वीकृत्य शिरसः उपरि स्थापयन्ति तदानीं पुष्पस्य संपर्केण सूत्रमपि स्त्रीणां शिरसः उपरि अलङ्कारतां गच्छति न केवलम् अत्रैव न किन्तु देवस्य शिरसः उपरि अपि पुष्पमालायाः अलङ्कारः भवति तत्रापि गच्छति सूत्रं कथं गच्छति केवलसूत्रं स्वीकृत्य यः कोऽपि जनः भगवतः श्रीकृष्णस्य वा श्रीनिवासस्य वा शिरसः उपरि नैव प्रक्षिपन्ति नैव स्थापयन्ति किन्तु पुष्पाणां स्थापनप्रसङ्गे तत्र पुष्पाणां संयोजनार्थं यत् सूत्रम्
उपयुक्तं तत् सूत्रं तत् तत्र राजते। ज्ञातं किल? आम् आचार्य। अतः विशेषवाक्यार्थेन, विशेषवाक्यार्थः कः? पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते इति विशेषवाक्यार्थः। विशेषवाक्यार्थेन सामान्यवाक्यार्थः समर्थितः। सामान्यवाक्यार्थः कः? गुणवत् वस्तु संसर्गात् याति स्वल्पोऽपि गौरवम् इति सामान्यवाक्यार्थः। एवञ्च स्वल्पोऽपि निकृष्टोऽपि पुरुषः गुणवत् वस्तु संबन्धात्, गुणवत् पुरुष संबन्धात् अथवा गुणवत् वस्तुनः पदार्थस्य संसर्गात् गौरवं याति, प्राप्नोति। पुष्पमालायाः अनुषङ्गेन संपर्केण सूत्रं, सूत्रं नाम किं? तन्तुः, थ्रेड्, तन्तुः शिरसि धार्यते इत्यत्र निर्गुणस्य गुणवत् संपर्कात् गौरव प्राप्ति रूपं सामान्यं प्रस्तुतम्। अत्र तन्तोः पुष्पमाला संबंधेन शिरसा वहन रूप गौरव प्राप्ति रूपेण अप्रस्तुत विशेषेण समर्थितम् इति अर्थान्तरन्यास लक्षण समन्वयः। By the association of an object possessing merits, okay, by the association of an object possessing merits, even a small insignificant thing attains a higher status. By the association of a garland of flowers, a thread is carried on the head. Here a general statement is given in the first half of the verse and it is substantiated by the particular statement in the second half. Hence here arthantaranyasa, dvitiya arthantaranyasa alankaraha. Nijadosha vrutamanasam अतिसुन्दरमेवा भाति विपरीतं पश्यति पित्तोपहतः शशिशुभ्रं शङ्खमपि पीतम् इति। अपरम् उदाहरणम्, अन्यद् उदाहरणम् एवं वर्तते। निजदोषावृतमनसाम् अतिसुन्दरं विपरीतम् इव आभाति। यस्य पुरुषस्य मनसि एव दोषः वर्तते, दोषयुक्त मनाः कः? सः पुरुषः। अतः तादृशस्य पुरुषस्य अतिसुन्दरं यद्वस्तु वर्तते तद्दृष्ट्वापि तत्र दोषवत् इदं वस्तु इति प्रतिभाति, विपरीतं प्रतिभाति। यद्यपि तद्वस्तु अत्यन्तं सुन्दरं भवति परन्तु एतद् न समीचीनम् इति वदति। कुतः? यतः तन्मनसि एव दोषः वर्तते। एवञ्च दोषयुक्तमनसां पुरुषाणाम् अथवा स्त्रीणां किं भवति? सुन्दरमपि वस्तु असुन्दरमिव आभाति। दिस् इस् द जनरल् स्टेट्मेंट। ओके। विशेषवाक्यार्थः कः? पश्यति पित्तोपहतः शशिशुभ्रं शङ्खमपि पीतम्। पित्तोपहतः पित्ताख्य दोषेण आविष्टः संबद्धः, पित्ताख्येन दोषेण संबद्धः कश्चन पुरुषः शशिशुभ्रं शङ्खमपि, शशिवत् चन्द्रवत् अत्यन्तं धवलवर्णयुक्तं शङ्खं दृष्ट्वा शङ्खः पीतः इति वदति। दोषः कुत्र वर्तते? तस्य चक्षुषि वर्तते। कः दोषः वर्तते? पित्तदोषः वर्तते। कामाले इति उच्यते अस्माभिः। दट इज व्हाट इज दैट? famous English word famous disease, that is
Александр, не знаете, как это на английском будет? Jaundice. Oh, Very good. Correct. So Jaundice. Alexander. So Jaundice, he knows very well. Yes. That is when a person is occupied by the jaundice, his eyes sight will become what color? Yellow. Yellow. So whatever the object may be, it seems like yellow only. That is the special statement. Pittopahataha, pittakkena doshena, jaundice doshena, upahataha, yuktaha, purushaha, shashishubram shankamapi, shashivatu, chandravatu, atyantam dhavalavarnayuktam, shvetavarnayuktam, shankam drishtva, पीतम पश्यति अयम शंकः पीतः इत्येव वदति अतः दिस इज स्पेशल स्टेटमेंट एवञ्च विशेषवाक्यार्थेन निजदोषावृतमनसाम् अतिसुन्दरमिवाभाति विपरीतम् इति सामान्यवाक्यार्थः समर्थितः अतः अत्र द्वितीयः अर्थान्तरन्यास अलङ्कारः वर्तते अतएव अस्माभिः शीघ्रं किमुच्यते हरे नमः इति उच्यते समीचीनम्